नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः प्रातः सन्द्रस्तभोजक्षिदिपदिवदसा प्रस्तुते मल्लदूर्ये सङ्घे राज्ञाञ्जमञ्जन्नव्ययुषिगदे नन्दगोपे विहर्म्यं कंसे सौधादिरूढे त्वमपि सहबल सानुगच्चारुवेषा रङ्गद्वारम् गदौः कुपितकुवलया पीढनागाबलीढम् पापिष्टापेहि मागाधुदमिवजसा निष्ठुरक्रुद्धबुद्ध अम्बष्टस्य प्रणोदान् अधिगजपजुषा कस्तिनागृह्यमाण केळीमुक्तो गोपीजकरशरीरस्पर्धिनम् कुम्भमस्य व्यापत्यालीयधाम् चरणभुविपुनर्निर्गतो वल्बुहासी अष्टप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडनिन आपाद्यभूमौ पुनरपिपदतस्तस्य दन्दं स जीवम् मूलादुन्मूलदन्मूलकमहिमहामौक्तिकान्यात्ममित्रे प्रादास्त्वंहारमेव ललितविरचितम् राधिकायै दिशेदि हृणानं दन्दमं स युधमथबलिनारङ्गमङ्गाभिषन्दम् त्वां मङ्गल्याङ्गभङ्गी रभसकृतमनोलोचनाभीक्षलोगा धन्यो हि नन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्येक्षण स्म त्रिजगदि वयमेवेदि पूर्णं ब्रह्मैव साक्षात् निरवधिवरमानन्दसान्द्रप्रकाशम् गोवेषुत्वम् व्यलासे न खलु बभुजनैस्तावदा वेदिदोः दृष्ट्वा धत्वम् तदेतम् प्रथममुपगते पुण्यकाले जनौघा पूर्णानन्दाविभावा സരസമഭിജുസ്തോൽ സ്മൃത ചാണൂരോ മല്ലവീരസ്ഥതർഭിരാമുഷ്ടിഗോമുഷ്ടിശാരീ